साक्षिणे नासयच्चेष वैभूतं तदेव सृजति प्रभुः पायत्येषा तपत्येषा वर्षत्येषा गभस्तिभिः येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदाच्च कृतवत्सैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः येन मापच्चु कृष्येषु कातारेषु वयेषु च कीर्तयन् पुरुषः कच्चिन्ना वसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणत्वं वदिष्यसि एवमुक्त्वा तदागस्यो जगामास यथागतम् एतत् कृत्वा महातेजनस्तशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष जत्वा तु परं हर्षमवाप्तवान् त्रिराचम्या सुषिद्भूत्वा धनुर्धराय वीर्यवान् रावणं प्रेक्ष हुष्टात्मा युद्धाय समागतम् सर्वयत्नेन महदावदे तस्य द्रुतो भवतु।